ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ ಶ್ರೀಕಂಠ ಅನ್ನುವುದು ಶಿವದೇವರ ಒಂದು ಹೆಸರು ಶ್ರೀ ಅಂದರೆ ಶಕ್ತಿ ಯಾರ ಕಂಠ ವಿಷವನ್ನು ಸಹಿಸಿಕೊಳ್ಳುವ ಶಕ್ತಿಯನ್ನು ಹೊಂದಿದೆಯೋ ಅವರು ಶ್ರೀಕಂಠ ಇವತ್ತು ನಾವು ಕೇಳುತ್ತಿರುವ ಶ್ರೀಕಂಠ ಮಂತ್ರವನ್ನು ಶ್ರೀಕಂಠಾಷ್ಟಕಂ ಅನ್ನುವ ಸ್ತೋತ್ರದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು ಈ ಶಕ್ತಿಶಾಲಿ ಅಪರೂಪದ ಶ್ರೀಕಂಠ ಮಂತ್ರವನ್ನು ಕೇಳುವುದರಿಂದ ಜೀವನದ ಎಲ್ಲ ಕಷ್ಟಗಳು ತಕ್ಷಣ ನಾಶವಾಗುತ್ತವೆ ಸಾಲಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ಮಕ್ಕಳಿಗೆ ಉತ್ತಮ ಭವಿಷ್ಯ ದೊರೆಯುತ್ತದೆ ನೌಕರಿಯಲ್ಲಿ ಬಡ್ತಿ ಸಿಗುತ್ತದೆ ನೌಕರಿಯಲ್ಲಿ ಪದೋನ್ನತಿ ಸಿಗುತ್ತದೆ ಭಯ ನಾಶವಾಗುತ್ತದೆ ಮತ್ತು ಗೆಲುವು ದೊರೆಯುತ್ತದೆ ಈ ಅಪರೂಪದ ಶ್ರೀಕಂಠ ಮಂತ್ರವನ್ನು ಕೇಳುವ ಮೊದಲು ಶಿವ ಅನ್ನುವ ಹೆಸರಿನ ಅರ್ಥವನ್ನು ತಿಳಿದುಕೊಳ್ಳೋಣ ಶಿವ ಅನ್ನುವುದು ವಶ ಅನ್ನುವ ಪದದಿಂದ ಬಂದಿರುವುದು ವಶಪದದ ಅರ್ಥ ಜ್ಞಾನೋದಯ ಯಾರು ತನ್ನ ಭಕ್ತರ ಜ್ಞಾನೋದಯ ಮಾಡಿಸುತ್ತಾರೋ ಅವರು ಶಿವ ಶಿವದೇವರು ತೇಜೋಮಯವಾಗಿದ್ದಾರೆ ಮತ್ತು ಭಕ್ತರ ಜೀವನದಲ್ಲೂ ಬೆಳಕನ್ನು ತುಂಬುತ್ತಾರೆ ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ ಸಾಲ್ಬೇಗವರ ತಾಯಿಯ ಹೆಸರೇನು ಎಂದು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಎಂದು ಹೇಳುತ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡೋಣ ಶಿವದೇವರ ಪ್ರಿಯ ಸಂಗೀತ ವಾದ್ಯ ಯಾವುದು ಎ ಕೊಳಲು ಬಿ ತಬಲ ಸಿ ವೀಣೆ ಡಿ ಡಮರು ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳುತ್ತೇನೆ ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀಕಂಠ ಮಂತ್ರವನ್ನು ನೂರ ಎಂಟು ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳೋಣ ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀಕಂಠಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ ಆಲ್ ಅನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ಯದ್ವಿದ್ಯೈವ جگದಾದಿ مخिलं ಪ್ರತಿಭಾತಿ ಸತ್ಯವತ್ಪೂರ್ವಂ జ్ఞಾನাৎ ಸೇವ್ಯಾತ್ சதತಂ ಶ್ರೀಕಂಠಂ පාದನಂ ರಕಲ್ಪತರುಹು ಯದ್ವಿದ್ಯೈವ جگದಾದಿ مخिलं ಪ್ರತಿಭಾತಿ ಸತ್ಯವತ್ಪೂರ್ವಂ ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत् पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत् पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् ज्ञानात्सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव प्रति जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः पाद यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव ते जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् ना... सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत् पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत् पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत् पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत् पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वं ज्ञानात् सेव्यात् सततं श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः यद्विद्यैव जगदादिमखिलं प्रतिभाति सत्यवत्पूर्वम् ज्ञानात् सेव्यात् सततम् श्रीकण्ठं पादनम्रकल्पतरुः